नारायण महादेव शिवराम गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं సనాతన పద్ధతిలో ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న 50 మందికి, సనాతన పద్ధతిలో ఈరోజు వివాహ వార్షికోత్సవం జరుపుకుంటున్న 50 మందికి, పూర్వాషాఢ నక్షత్రంలో జన్మించిన 50 మందికి అనేక వేదోక్త ఆశీర్వచనములు, శుభాభినందనలు. అందరినీ కూడా గోదావరి మండలాంతర్గత జరగవరం గ్రామస్థిత అగస్త్య మహర్షి ప్రతిష్ఠిత వేదరక్షక శ్రీదేవి భూదేవి సమేత శ్రీ కేశవ స్వామి సదా కాపాడాలని ఆకాంక్షిస్తూ ముందర పూర్వాషాఢ నక్షత్రం ఓం समुद्रं गावमेदे ताएदमध्यो झाडाध्यर्नरोन् ततो वेताः समुद्रं गावभ्यदेन् समुद्रं गावे गावभिजेते केतेन विदायते यौतेन देवं वेद स्तोत्रजोते अध्यस्ताः गाढा देवो याति भवना निपश्यन्नो अक्लं दोकं मृणीमहे होतारं विश्ववेदकम् अस्य यज्ञस्य सुकृतं कद्रुद्धाय प्रचेतसे मीढुष्टमाय तव्यसे भवते मशन्तमगुरुते अधिदेवता प्रत्यदेवता सहित आदित्यग्रहानुग्रहसिद्धिरस्तु मित्र रवि सूर्य भानु खगपूष हिरण्यगर्भ मरीत्यादित्य सवित्रर्क भास्करेभ्यो नमः छायामित्रे उषा समुद्या समेत श्री सूर्यनारायण परब्रह्मणे नमः साष्टांग नमस्कारान् समर्पयामि। ओम उभयामगृहीतोऽस्युभयामगृहीतोऽभयामगृहीतोऽसि सूर्याय सूर्यायाश्चुभयामगृहीतोऽभयामगृहीतोऽसि सूर्याय अस्य सूर्याय सूर्यायास्य सूर्याय त्वा सूर्यायास्य सूर्याय त्वा सूर्याय त्वा सूर्याय सूर्याय त्वा प्राजस्वदे प्राजस्वदे त्वा सूर्याय सूर्याय त्वा प्राजस्वदे त्वा प्राजस्वदे प्राजस्वदे त्वा प्राजस्वद एष एष प्राजस्वदे त्वा प्राजस्वद एष प्राजस्वद एष एष प्राजस्वद प्राजस्वद एष देद एष प्राजस्वद प्राजस्वद एष दे एष देद एष एष दे योरिस्त एष एष दे योरे ये योरिस्ते दे योरि सूर्याय सूर्याय योरिस्ते दे योरि सूर्याय योरि सूर्याय सूर्याय योरि योरि सूर्याय त्वा सूर्याय योरि योरि सूर्याय त्वा सूर्याय त्वा सूर्याय सूर्याय त्वा प्राजस्वदे प्राजस्वदे त्वा सूर्याय सूर्याय त्वा प्राजस्वदे त्वा प्राजस्वदे प्राजस्वदे त्वा प्राजस्वदे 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 उज्जलज्जमित्रवः समत्ताल्वे अलेलगा देवेराल विद्युताये निम्रो जन्मधरान् कृते उज्जलज्जमिनोभजा
पिता पुत्रेभ्यो यदा तस्य लोदे सूर्य उज्जलज्जमित्रवः आरोहल्लुत्तरान् दिवम् रुद्रोगं मम सूर्य हरिमाणं च नाशय शुकेषु मे हरिमाणम् रोमणाकाशदुद्भसे अथो आर्द्रवेषु मे हरिमाणं निदुद्भसे उदगादेवादिक्य विश्वेरसहदासः द्विशतं मम रन्धयन्नु मोहन्दुशतोरथम् यो नश्य पादशपदा यश्चलश्यपदश्यपादु उषाश्चतुस्वेन मृक्ष सर्वं पापगो समोहताम् यो नः सबद्धो योरणः मन्तोऽभिलाषति देवाः इद्धस्यैव प्रच्छायतः पादस्योच्छेष किञ्चन अवदुष्टः परापदः शरा ब्रह्मसगोंसितः गच्छामित्रान् प्रविश नैषां कञ्चनोच्छेषः अपायो यज्ञयो रसः तमः स्वाहामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि शतमानं भवति शतायुः पुरुषश्चतेन्द्रिय शिवेन्द्रिये प्रतिष्ठते अधिदेवता प्रत्यधिदेवता सहित पूर्वाषाढा नक्षत्रादिश्चाल देवतानुग्रहेण अधिदेवता प्रत्यधिदेवता सहित आदित्यग्रहानुग्रहेण छायापट्टिने उषासमुज्ञातवेद श्री सूर्यमूर्ति प्रसादेन गोदावरी मंडलांतर्गत यरगवरं ग्रामस्थित अगस्त्य महर्षि प्रतिष्ठित वेद रक्षक श्रीदेवी भूदेवी समेत श्री केशव स्वामी दिव्यानुग्रहेण शारदा चंद्रमौलेश्वर दिव्यानुग्रहेण लक्ष्मी प्रसन्न वेंकटेश्वर स्वामी दिव्यानुग्रहेण वेद पुरुषानुग्रहेण च समस्त भक्तजनानां सकुटुंबानां सबान्धवानां सपरिवाराणां क्षेम स्थैर्य धैर्य वीर्य अभयारोग्य ऐश्वर्याभिवृद्धिरस्तु देशोऽयं निरुपद्रवोऽस्तु विश्वस्य कल्याणवस्तु सर्वे जनाः सुखिनो भवन्तु चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु भारतशैलिकानां वैदिकमार्गप्रवर्तकानां च वीर्यवत्तरत्वसिद्धिरस्तु विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं हरिं रामं गोविन्दं दधिवामनं विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं हरिं रामं गोविन्दं विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं हरिं रामं गोविन्दं वामं शिवराम गोविन्द नारायण महादेव शिवराम गोविन्द नारायण महादेव शिवराम गोविन्द नारायण